सत्तमेनं सुविरूढमूल यसंग शस्त्रेण दुरेण चित्वा तदप्पदं तत्परिमार्गितव्यम् यदादित्यगतं तेजो यदनुपासयते किरं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो यदि मामहं नामानिश्च च भूतानि धारयाम्यहमोजसा कुशाणि चौषधि सर्वा सोमो भूत्वा रसात्मकः यस्माक्षरमतीतोऽहं मक्षरादपि चोत्तमः अतोऽसि लोके वेदेश कथितः पुरुषोत्तमः यस्मामेव सम्भवो जानाति पुरुषोत्तमः स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमांसः कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।